వాసవి సన్నిధి అవే మాకు పెన్నిది కనుపించని వాసవాంబ కనులలోన ఉన్నది వాసవి సన్నిధి. కుసుమ శ్రేష్ఠి కూతురివై వైశ్య కులములో వెలసి కుసుమ శ్రేష్ఠి కూతురివై వైశ్య కులములో వెలసి విష్ణువర్ధన రాజుతో నీవు సాధించిన సాత్విమణివి విష్ణువర్ధన రాజుతో నీవు సాధించిన సాత్విమణివి నీ చరితము వినినా కనినా మా జన్మ తరించునమ్మా నీ చరితము వినినా కనినా మా జన్మ తరించునమ్మా వాసవి సన్నిధి అవే మాకు పెన్నిది కనుపించని వాసవాంబ श्री श्वेतरागे वैष्णवंतरे हरिते नमोवादे मुखोत्थिते भरतवदेशे भरतखण्डे दक्षिणविभागे श्रीशैलस्य वायुव्यप्रदेशे कृष्णागोदावरीयोर्मध्यदेशे समस्तदेवता ब्राह्मणा हरिहरगोचरणसन्निधौ अस्मिन् वर्तमानज्ञानहारिकामनादिना शायिवानश्रे प्रभवाज्येष्ठसंवत्सराणां मध्ये स्वस्ति श्रीचान्द्रमानिना विश्वावसुनां संवत्सरे दक्षिणाग्ने श्रीमन्तऋतौ पुष्यमासे कृष्णशुक्लपक्षे चतुर्दश्यां लक्ष्मीवासयुक्तायां चतुर्कार्येषु नक्षत्रेषु योगेषु करण एवं विशेषविशिष्टायाम् अस्याः कुचप्रभोत्वस्य विनोदमानामधेस्य स्वातिनामधेस्य विक्रमप्रभोत्वस्य सुरेशनामधेस्य शोभिनामधेस्य गोरखप्रभोत्वस्य वेंकटेशनामधेस्य भाग्यलक्ष्मीनामधेस्य इक्ष्वाप्रभोत्वस्य भास्करपुत्रानामधेस्य महानामधेस्य अडीशप्रभोत्वस्य नरसिंहानामधेस्य वाणीश्रीनामधेस्य पुरुषप्रभोत्वस्य रमेशकुमारनामधेस्य महालक्ष्मीनामधेस्य नाभिलप्रभोत्वस्य विनयकुमारनामधेस्य श्रीवाणीनामधेस्य नाभिलप्रभोत्वस्य सुधाप्रभुत्रानामधेस्य अमरीश्वरीनामधेस्य त्रिशक्रगोत्रोद्भवस्य भीष्मानामधेस्य सरलादेवीनामधेस्य श्रीशक्रगोत्रोद्भवस्य सूर्यनारायणनामधेस्य विजयानामधेस्य मिथुनप्रगोत्रोद्भवस्य चण्डकेशौनामधेस्य अनुराधानामधेस्य मोहप्रगोत्रोद्भवस्य पुरुषोत्तमनामधेस्य राजकलानामधेस्य मिथुनप्रगोत्रोद्भवस्य रामलोनामधेस्य भारतीनामधेस्य सानप्रगोत्रोद्भवस्य मल्लेशनामधेस्य मानसानामधेस्य चन्द्रप्रगोत्रोद्भवस्य राजेशनामधेस्य अरुणानामधेस्य चन्द्रप्रगोत्रोद्भवस्य विश्वनाथनामधेस्य लक्ष्मीनामधेस्य शानप्रगोत्रोद्भवस्य वीरेन्द्रनामधेस्य दमयन्तीनामधेस्य रण्टप्रगोत्रोद्भवस्य राममोहननामधेस्य जयसुधानामधेस्य पुण्यशलगोत्रोद्भवस्य हरीशनामधेस्य प्रबलिकानामधेस्य जानप्रगोत्रोद्भवस्य राघवेन्द्रबाबुनामधेस्य स्वातिधर्मपत्नीसमेतस्य सहाकुटुम्बानां चतुर्विलगोत्रोद्भवस्य रविकिरणनामधेस्य सरोजानामधेस्य सहाकुटुम्बानां पडिशलगोत्रोद्भवस्य गिरीशनामधेस्य अन्नपूर्णानामधेस्य सहाकुटुम्बानां पेड्लिकुलगोत्रोद्भवस्य
जगदीश्वरनामधेयस्य अरुणानामधेयस्य सह कुटुम्बानां गुरुकुलगोत्रोद्भवस्य वल्लभनामधेयस्य सूर्यावतीनामधेयस्य सह कुटुम्बानां श्रीलग्नगोत्रोद्भवस्य वेंकटेश्वरनामधेयस्य सत्यवतीनामधेयस्य सह कुटुम्बानां मूलकुलगोत्रोद्भवस्य विद्यासागरनामधेयस्य कुमाराणीनामधेयस्य सह कुटुम्बानां आयुष्याभिवृद्ध्यर्थम् अंदर ममानुकुलंदरु కూడా सह कुटुम्बानां आयुष्याभिवृद्ध्यर्थं क्षेमस्थैर्यवीर्यविजय अभयायारोग्यैश्वर्याभिवृद्ध्यर्थं धर्मार्थकामि मोक्षार्थं श्री महाकाली महालक्ष्मी महासरस्वती स्वरूपिणी वासवी कन्यका परमेश्वरी देवता संपूर्ण गृहपटाक्षवीक्षणवसिद्ध्यर्थं लक्ष्मीवासविद्ये यजमान